Dhyanam, we Dhyanam, 12th. Dhyanam. Om Vidyuddama Samaprabham Mrigapati Skandasthitam Bhishanam Kanyabhi Karwal Khet Vilasad Kanyabhi Karwal Khet Vilasad Bhastabhira Sevitam Complete. Om Vidyuddama Samaprabham Mrigapati Skandasthitam Bhishanam Kanyabhi Karwal Khet Vilasad Bhastabhira Sevitam. Louder. Again. Hastaischakra-gadasi-khet Vishikhansh Chapam Gunam Tarjanim Bibhranam Bibhranam Manalatmikam Shashidharam Durgam Trinetram Bhaje. Om Vidyuddama Samaprabham Mrigapati Skandasthitam Bhishanam Kanyabhi Karwal Khet Vilasadhastabhira Sevitam Hastaischakra Gadasi Khet Vishikhanschapam Gunam Tarjanim Bibhranamanalaatmikam Shashidharam Durgam Trinetram Bhaje. Again. Om Vidyuddam Samaprabham Mrigapati Skandasthitam Bhishanam Kanyabhi Karwal Khet Vilasadhastabhira Sevitam Hastaischakra Gadasi Khet Vishikhanschapam Gunam Tarjanim Bibhranamanalaatmikam Shashidharam Durgam Trinetram Bhaje. Om Devyuvacha Ebhistvaischa mam nityam Toshyate yas samahitaah. Again. Tasyaham sakalam badham nashayishyamya sanshayam. Tasyaham sakalam badham nashayishyamya sanshayam. Nashayishyamya asanshayam. That जो भी इस स्तोत्र का एभिस्तवैश्च माम नित्यम स्तोष्यते या समाहिता, that जो भी इस स्तोत्र का नित्य पाठ करते हैं, तस्याहम सकलाम बाधाम नाशयिष्याम्य संशयम, वटेवर जो भी उनके ऑब्स्ट्रक्शंस हैं, ऑब्स्टेकल्स हैं, बाधा है, वो मैं दूर करती हूँ, इसमें कोई संशय नहीं है। ये है नाशयाम्य असंशयम, बट वो संधि है तो नाशयिष्याम्य संशयम। एभिस्त्वैश्च मां नित्यं स्तोष्यते यः समाहितः। तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम्। Louder. Again. मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ते तद्वद् वधं शुम्भनिशुम्भयोः। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ते तद्वद्वधं शुम्भनिशुम्भयोः। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ते तद्वद्वधं शुम्भनिशुम्भयोः। Again. मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ते तद्वद्वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्य उत्तमम् मम माहात्म्यमुत्तमम्। Again. It should be continuous. Mama mahatmyamuttamam. कहाँ रुकना, कहाँ क्या? अभी this is last chapter 12. Ta is half, ma is half. So वहाँ पे कोई ब्रेक लगाने की सेंस बनती है। मम माहात्म्यमुत्तमम्। यस, अभी अपने आप हो गया ना ठीक। Half letters are like this, अगर वो नहीं सही करोगे then ऐसे ही गड़बड़ रहेगा। अष्टम्यां च चतुर्दश्यां नवम्यां, now ma is again half and अष्टम्यां नवम्यां चैकचेतसः, then श्रोष्यन्ति श is half, भक्त्या क is half, माहात्म्य म त is half, म is half. पढ़ते हुए इन सब चीज़ों को देख ही नहीं रहे तो सही आएगा ही नहीं। ये चीज़ मैंने बोली थी, वंस you are convinced कि हमने पढ़ रखा है तो ये सब चीज़ों को नोटिस नहीं करोगे साइकोलॉजिकली। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किंचित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम। भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदा भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम्। Again. न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदा भविष्यति न दारिद्र्यं। Daridryam, there is a daridryam. दारिद्र्यं न चैवेष्ट वियोजनम्। Again. न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदा भविष्यति न दारिद्र्यं न चैवेष्ट वियोजनम्। शत्रुतो न भयं तस्य। शत्रुतो न भयं तस्य। दस्युतो वानराजतः। दस्युतो वानराजतः। न शस्त्रानल। न शस्त्रानल। शस्त्रानल। तोयो। तोयो। घात। घात। मतलब ना शस्त्र ना अनल मीन्स फायर, ना तोय वाटर, घात कदाचित् संभविष्यति मीन्स बाय एनी मीन्स हानि नहीं होती। ये जो द्वादश अध्याय है इसमें it is like फलश्रुति। इसमें देवी वो क्या कहते हैं, वरदान देती है देवताओं को। सो उसमें फिर वो ये सारा आता है कि इसके पारायण से क्या होता है। तो वो अब देवी उनको जो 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 वरदान दे रही है देवता उसको, उसका वर्णन है। सो वो बताते हैं न दुष्कृतम किंचित दुष्कृतोत्था न चापदा भविष्यति न दारिद्र्यम न चैवेष्ट वियोजनम। कि किसी तरह के कोई भी हानि नहीं होती, कुछ बुरा नहीं होता, दारिद्र्य का नाश होता है। एंड शत्रुतो न भयम तस्य दस्युतो वा न राजता, कि कहीं आपसे ऊपर वाले जितने हायर रैंक के लोग हैं they always remain friendly with you, और जितने शत्रु है उसका भय नहीं रहता है। न शस्त्रानल तो योगात कदाचित संभविष्यति, किसी तरह से कोई भी आपदा नहीं आती, ना शस्त्र अस्त्र, अनल फायर, तो वाटर। तस्मान् ममैतन्माहात्म्यं तस्मान् ममैतन्माहात्म्यं महात्म्यं not महात्म्यं, हाँ अगेन। अगेन। पठितव्यं समाहितैः तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः। श्रीत्वं च सदा भक्त्या परं स्वस्त्यनं हि तत्। Okay. श्रोतव्यं च सदा भक्त्या परं स्वस्त्यनं हि तत्। श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। Again. श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यनं हि तत्। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं च हि तत्। 4 times. Louder. तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। तस्मान् ममैतन्माहात्म्यं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। 4th time. तस्मान् ममैतन्माहात्म्यं गलत, अभी भी गलत। तस्मान् ममैतन्माहात्म्यं पठितव्यं पठितव्यं स्टार्टिंग से। तस्मान् ममैतन्माहात्म्यं पठितव्यं गलत, स्टार्टिंग से। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः। गलत। त is complete ना, पठितव्यम आप पठितव्यम बोल रहे हो, that means त is half, but त is complete. पठितव्यम। अगेन। तस्मान् ममैतन्माहात्म्यं पठितव्यं फिर वही गलती। बट आपका तो हाफ है जो आप बोल रहे हो। पठितव्यम, पठितव्यम एंड पठितव्यम कुछ फर्क है दोनों में? That is what I am saying. हाँ, अब ये इसमें और जो पहले बोल रहे थे कुछ फर्क महसूस हो रहा है? हाँ, यही गलती है ना, यही मैंने कल बोला था। If you are convinced के पढ़ रखा है तो आप सुनोगे ही नहीं, फिर तो और भी अच्छी बात है। अगेन। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। अगेन। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। First is listen my rendition जो मैं पढ़ रहा हूँ, then read. आप वो तो सुन ही नहीं रहे हो जो मैं बोल रहा हूँ। for sure. और उसके बाद सीधा पढ़ने बैठोगे तो how will you get to know कि उसको क्या बोलना है? हाँ, that is what I said. हाँ, that is what I said. आपने अगर वही perception, no, it is not because of that you are saying कि मुझे आता है। ये जब एक ये it is called psychology. Once आपने जो चीज़ को प्रैक्टिस किया है या पढ़ा है तो आपके लिए उस चीज़ को दोबारा से प्रैक्टिस करना या पढ़ना या सीख पाना बहुत मुश्किल है। It is psychological. Once जैसे हम एक सब्जेक्ट पढ़ लेते हैं एक क्लास में, उसको दोबारा अगर पढ़ना पड़े it is far more difficult, और वो समझ में भी आ ही आता है। Why? Because वो पहले हमने एक उसका अपने चित्त पे बना लिया है इम्प्रेशन, अब उसको इरेज करके दोबारा से रीराइट करना पड़ता है, तो हमारे पास डबल काम होता है करने के लिए। जबकि लोग क्या करते हैं, दे क्योंकि वो कन्विंस्ड है कि हम तो इसको हमारी मेमोरी में ये फीड है, तो वो डबल काम करने की बजाय आधा करते हैं जबकि उनको ज़्यादा काम करने की ज़रूरत होती है। उनको पहले इरेज करना है पुराना एंड then rewrite करना है। अरे उसका मतलब यही है कि your mind is convinced, that is why that is happening. Again, okay, मेरे साथ बोलना है दो बार, चाहे बुक मत देखो, सुनो और मेरे वर्ड्स को कैच करके साथ में बोलना है, चाहे तो आंखें बंद करके बोल सकते हो। लर्निंग प्रोसेस में जो मैं बोल रहा हूँ वो ज़्यादा इम्पोर्टेंट है, बुक में जो है that is secondary. तो चाहे तो बुक क्लोज करके मेरे साथ पढ़ो, that is more effective. अगर गुरुकुल में जाते हैं वहाँ पे स्टूडेंट्स जितने भी होते हैं उनके हाथ में कभी बुक नहीं होती। They always learn word by word. Teacher जो बोलेगा they will repeat 4 times 5 times, और ये पेन टेकिंग प्रोसेस है, it is not one time task. और बुक्स तो ये अब चली है, गुरुकुल परंपरा में कहाँ बुक्स होती थी? वो खाली जो गुरु शिष्य परंपरा यही होती है, वर्ड ऑफ माउथ, वो एक से एक शब्द बाय शब्द। संगीत भी ऐसे ही है, ये जितनी हमारी प्राचीन कलाएं हैं they are word to mouth. गुरु जो बोलेगा वो वहाँ पे जो स्वर बोलता है हमें बजाना है साथ में, एंड इसमें भी जो उसने बोला we have to catch it. Try to avoid book और मेरे साथ सुन सुन के बोलने का प्रयास करो। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। हाँ, साथ में बोलना भी है। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। अब बोलो। हाँ, अभी आ गया ना एकदम परफेक्ट। Again, louder louder. श्रोतव्यं च सदा भक्त्या फलं स्वेन हि तत्। उपसर्गान् शेषांस्तु उपसर्गान् शेषांस्तु महामारी समुद्भवान् महामारी समुद्भवान् तथा त्रिविध तथा त्रिविधमुत्पन्न उत्पातं तथा त्रिविधमुत्पातं माहात्म्यं शमयेन् मम उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन् मम। उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन् मम। तो वो बताती है that उपसर्गान शेषांस्तु महामारी समुद्भवान, जितनी ये अभी जैसे महामारी चल रही है ना पूरे विश्व में, तो तथा त्रिविधमुत्पातं माहात्म्यं शमयेन मम, कि मेरे इस महात्म्य से उसका भी शमन होता है, शमयेन ममा। इसलिए इस टाइम पे जितने लोग ज़्यादा मिलके, आप देखेंगे मैंने बहुत जगह पे देखा अभी इस टाइम पे जितने भी देवी उपासक हैं वो सभी मिलके सप्तशती का रोज़ कर रहे हैं अनुष्ठान। क्यों? क्योंकि वो जितना और देवी की ऊर्जा उत्पन्न होती है वो ये सारी महामारी को शांत करती है। तो वो एक बहुत बड़ा इसका प्रभाव है कि जहाँ पे भी कोई उपद्रव है, महामारी है, वो शांत हो जाता है। यत्र तत् पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। यत्र तत् पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। ये जो इसमें सम्यक ये ड जो होता है ड, उसके साथ नेजल साउंड है, तो टंग को पीछे की ओर टच करते हैं सम्यक, और नाक से हल्की सी आवाज आती है। तत् यत्र तत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। यत्र तत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। यत्र तत् पठ्यते लाउडर। यत्र तत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजायां अग्निकार्ये महोत्सवे सर्वं ममैतच्च चरितं उच्चार्यं श्राव्यमेव च सर्वं ममैतच्च। चरितम् उच्चार्यं श्राव्यमेव च। सर्वं ममैतच्चरित्रमुच्चार्यं श्राव्यमेव च। अब यहाँ पे च आधा फिर पूरा है, तो उससे क्या होगा? थोड़ा दबा के लंबा जाएगा ना, because double है। ममैतच्चरितमुच्चार्यम। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। जानता जानता वापि, जानता जानता वापि, बलिपूजां तथा कृतां, बलिपूजां तथा कृतां, प्रतीच्छिष्याम्यहं, प्रतीच्छिष्याम्यहं, प्रतीच्छिष्याम्यहं प्रीत्या, प्रतीच्छिष्याम्यहं प्रीत्या, वह्नि होमं तथा कृतं, वह्नि होमं तथा कृतं। जानता जानता वापि बलिपूजां तथा कृतां, प्रतीच्छिष्याम्यहं प्रीत्या वह्नि होमं तथा कृतं। जानता जानता वापि बलिपूजां तथा कृतां, प्रतीच्छिष्याम्यहं प्रीत्या वह्नि होमं तथा कृतम्। शरत्काले महापूजा, शरत्काले महापूजा, क्रियते या च वार्षिकी, क्रियते या च वार्षिकी, तस्यां ममैतन्माहात्म्यं, तस्यां ममैतन्माहात्म्यं। हाँ, हो गया ना ठीक। तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः, तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः। शरत्काले महापूजा क्रियता या च वार्षिकी, तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः। अगेन। शरत्काले महापूजा क्रियते या च वार्षिकी, तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः। सर्वाबा, हाँ, इसमें एक है शरद काले महापूजायाम पूजा क्रियते या च वार्षिकी। तो दो टाइम मेन बताए, वन is Sharad काल, that is one Sharadiya Navratri in the October, September October में आते हैं, और वार्षिकी मीन्स वर्ष के बिगनिंग में ही, अभी चैत्र नवरात्रि में है। तो ये दो जो है वो प्रधान उसने बताए हैं। That तो पीछे कुछ श्लोक में बताए हैं, यत्र तत्पठ्यते सम्यक नित्यम आयतने मम सदन तद्विमोक्षामि सानिध्यम तत्र मे स्थिता। That जो लोग इसका पाठ करते हैं वो मेरा उनके पास सानिध्य हो, वो मेरे सानिध्य को अनुभव कर सकते हैं। They can experience and you will also experience. आप जब इसका थोड़ा रेगुलरिटी में पाठ करना चालू करते हैं, you will sense the presence of Devi. Not like जैसे वो होता है ना कोई पास में से निकल के गया ऐसा नहीं है, कुछ ड्रामेटिक फिल्मी कुछ नहीं है। Means आपको एक उत्साह, एक प्रसन्नता, एक लाइटली चेयरफुल पर्यावरण का अनुभव होता है आसपास। और आपको समय समय पर ये अनुभूति होती है कि आपके ऊपर एक अनंत कृपा है। You have lots and lots of blessings of divine. बलि प्रदाने पूजायाम अग्नि कार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। That हाँ, पूजा बलि प्रदाने पूजायाम अग्नि कार्य महोत्सवे के ये जो महोत्सव, ये दो बताए ना अभी, one is Chaitra Navratri and Ashwin Navratri. सर्वं ममैतत् उच्चार्यं श्राव्यमेव च, तो इस टाइम पे इसका उच्चारण करना और इवन सुनना भी। ये जब चंडी होमा होता है अभी, तो वहाँ पे हम बोलते हैं ना कि हो, अगर कुंड में सब लोग नहीं बैठ सकते हैं तो कोई इतना बड़ी बात नहीं है, वहाँ पे खाली बैठना ही इनफ है। उस आभा मंडल में जहाँ पे देवी प्रत्यक्ष उस समय है और इतना मंत्रों का उच्चारण हो रहा है, तो वो भी वही बोल रही है that उच्चार्यम श्राव्यमेव च, कि वहाँ पे खाली उसको सुन भी ले तो भी आपको पूरा मिलता है। जानता जानता वापि बलि पूजां तथा कृतं प्रतिच्छस्याम्यहं प्रीत्या वह्नि होमं तथा कृतं। कि उस टाइम पे होमा करना एंड ये सब वो तो पूजा का पाठ है ही, तो इसका महत्व है। शरद काले महापूजायां तीर्थे च वार्षिकी तस्याहं मम एतन्माहात्म्यं श्रुत्वा भक्ति समन्विताः। नेक्स्ट, सर्वाबाधा विनिर्मुक्तो धन धान्य सुतान्वितः। मनुष्यतो तत्प्रसादेन भविष्यति न संशय। अगेन, सर्वाबाधा विनिर्मुक्तो धन धान्य सुतान्वितः मनुष्यतो मत्प्रसादेन भविष्यति न संशय। अगेन, सर्वाबाधा विनिर्मुक्तो धन धान्य सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशय। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। अगेन, श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। Again, Ripava Sanchayam Yanti Kalyanam Chopapadyate Nandate Cha Kulam Punsam Mahatmyam Mama Shrinvatam. संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। Again. संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वताम्। Again or louder. संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वताम्। शांति कर्मणि सर्वत्र। शांति कर्मणि सर्वत्र। तथा दुःस्वप्नदर्शने। तथा दुःस्वप्नदर्शने। ग्रहपीडासु। ग्रहपीडासु। चोग्रासु। चोग्रासु। माहात्म्यं। माहात्म्यं। शृणुयान्मम। शृणुयान्मम। शांति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम। शांति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम। Again. शांति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम। उपसर्गाशमं यान्ति। उपसर्गाशमं यान्ति। ग्रहपीडाश्च दारुणाः। ग्रहपीडाश्च दारुणाः। दुःस्वप्नं च निर्भिर्। दुःस्वप्नं च नृभिर्। दृष्टं। दृष्टं। नृभिर्दृष्टं। नृभिर्दृष्टं। सुस्वप्नं। सुस्वप्नं। उपजायते। उपजायते। दुःस्वप्नं च निर्भिर्दृष्टं सुस्वप्नमुपजायते। दुःस्वप्नं च निर्भिर्दृष्टं सुस्वप्नमुपजायते। के शांति कर्मणि सर्वत्र तथा दुःस्वप्न दर्शने। के मेरी देवी says that इसके साधना से हर प्रकार की शांति होती है। अब वो कैसे? She says दुःस्वप्न दर्शने ग्रह पीड़ासु चोग्रासु महात्म्यम शृणुयान्मम। That अगर कोई बहुत ग्रह पीड़ा भी है, there are certain ग्रह दोषा, कुछ ऐसे ग्रह दोष है सो जिनका कोई एस्ट्रोलॉजिकली रेमेडी नहीं है, तो वहाँ पे जो विद्वान लोग हैं वो यही रिकमेंड करते हैं कि आप अपने सप्तशती का चंडी पाठ का अनुष्ठान कराइए। और कुछ ऐसे वास्तु दोष भी हैं जिनका कोई रेमेडी नहीं है शास्त्र में, तो वहाँ पे जो वास्तुशास्त्र के विद्वान हैं वो भी यही रिकमेंड करते हैं that you do the अनुष्ठान ऑफ चंडी। Why? Because वो कहती है शांति कर्मणि सर्वत्र, कोई भी उपद्रव है तो उसकी शांति इससे होती है। शांति कर्मणि सर्वत्र तथा दुःस्वप्न नाश दर्शने ग्रह पीड़ासु चोग्रासु। उपसर्गा शमं यान्ति ग्रह पीड़ाश्च दारुणा। That whatever, वही जो अभी बोला, उपसर्गा शमं यान्ति ग्रह पीड़ाश्च दारुणा, जो भी ग्रह पीड़ा है जिसका कोई रेमेडी भी नहीं है, एंड या जो बहुत कष्टदायक है, दारुण, जिसमें बहुत मीन्स चैलेंजिंग टाइम जिसको बोलते हैं, तो उस टाइम पे भी this particular Saptashati ये बहुत उसको शांत कर देता है जो ट्रबलसम या डिफिकल्ट टाइम है। बालगृहाभिभूतानां बालानां शान्तिकारकम्। बालगृहाभिभूतानां बालानां शान्तिकारकम्। अगेन बालगृहाभिभूतानां बालानां शान्तिकारकम् संघातभेदे च नृणां। संघातभेदे च नृणां। मैत्रीकरणमुत्तमम्। मैत्रीकरणमुत्तमम्। संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। बालगृहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। बालगृहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां। दुर्वृत्तानां शेषाणां। बलहानिकरं परं। बलहानिकरं परं। रक्षोभूतपिशाचानां। रक्षोभूतपिशाचानां। पठनादेव नाशनम्। पठनादेव नाशनम्। दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनम्। दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनम्। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम्। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम्। अगेन। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम्। आज इतना ही, remaining we will do tomorrow. अभी है ना, अभी वो है उत्तम चरित्र पारायणम।